श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 27 सप्तविंशः सर्गः। इत्युक्ता सीतया घोरा राक्षस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तथा ख्यातुं रावणस्य तरस्विनः। ततः सीताम् उपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थम् अनर्थार्थम् अताब्रुवन्। अत्योदानीं तवा नार्ये सीतापापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतत् यथा सुखम्। सीतां ताभिरनार्याभिर्दृष्ट्वा सन्तर्चितां तथा राक्षसी त्रिजटा वृद्धा शयाना वाक्यमब्रवीत्। आत्मानं घातता नार्या न सीतां भक्षयिष्यत जनकस्य सुतामिष्टां स्नुषां दशरथस्य च। स्वप्नो ह्यत्यमया दृष्टो दारुणो रोमहर्षणः राक्षसानाम् अभावाय भर्तुरस्याभवाय च। एवमुक्तास्त्रिजटया राक्षस्य क्रोधमूर्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटां तामिदं वचः। कथयस्व त्वया दृष्टः स्वप्नेयं गीतृशो निशि। तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतम्। उवाच वचनं काले त्रिजटा स्वप्नसंश्रितं गजदन्तमयीं दिव्यां शिबिकाम् अन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्ताय राघवः। शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः। स्वप्ने चात्यमया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता। रामेण संगता सीता भास्करेण प्रभायता। राघवस्य मया दृष्टश्चतुर्दन्तं महागजम् आरूढः शैलसंकाशं चचार सह लक्ष्मणः। ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ। ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दन्दिनी भर्ता परिगृहीतस्य जानकी स्कन्दमाश्रिता। भर्तुरङ्गात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जती। ततस्ताभ्यां कुमाराभ्याम् आस्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः। पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयम् इहोपयादः काकुत्स्थः सीतया सह भार्यया। आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः। एवं स्वप्ने मया दृष्टो रामो विष्णुः पराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया
न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादत्यत् रावणः पतितो भुवि कृष्यमाणस्त्रिया दृष्टो मुण्डकृष्णाम्बरः पुनः रतेन करयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलं सह नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दपेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्यशिरा भूमौ गर्तभात् भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिक्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरन्नरकोपमं मलपङ्गं प्रविश्याशु मग्नस्तत्र स रावणः कण्डे बत्त्वा दशग्रीवं प्रमदारक्तवासिनी कालीकर्तमलिप्ताङ्गी दिशं यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुधाः सर्वे मुण्डास्तैलसमुक्षिताः वराहेन दशग्रीवः शिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिनिर्घोषैर्नृन्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनं चतुर्दन्तं गजं दिव्यम् आस्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैहायसम् उपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्का चेयं पुरी रम्या सवाजिरथकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरुक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रते अपगच्छत नश्यध्वं सीतामापसराघवग घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासम् अनुवृतां वर्षितां दर्जितां वापि नानुमंस्यति राघवः
तदलं क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचामवैदेहीम् एतद्धीमम रोचते यस्यामेवं विदस्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचत्वं राक्षस्य किं विवक्षया राघवाद्दिभयं घोरं राक्षसानाम् उपस्थितं प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चित् उपलक्ष्ये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैकुण्ठमात्रं तु शङ्गे दुःखमुपस्थितम् अदुःखार्हामिमां देवीं वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थितां राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्यामहत्प्रियं दृश्यते च स्फुरच्चक्षुः भस्मपत्रमिवायतम् ईषच्च हृषितो वास्या दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिमः स्वयश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम्. लास्ट श्लोक मोक्षाब्धिरागम्. पक्षी च शाकानिलयप्रहृष्टः पुनः पुनश्चोत्तम सान्त्ववादी सुस्वागतां वाचम् उदीरयानः पुनः पुनश्चोदयतीव हृष्टः इति श्रीमद् रामायणे सुन्दरकाण्डे 17 सर्गः.